मन्त्रपूरितहनुमान् स्तोत्रम् रं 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 रक्तवर्णं दिनकरवदनं दीक्षदंश्राकरालं रं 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 रम्यतेजं गिरिचलनकरम् कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालवेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि खं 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 खर्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खर्गरूपं त्रिभुवननिलयं देवतासुप्रकाशं खं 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 खम्-खम्-खम्-कल्पवृक्षं। मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि यं यिं यिं इन्द्रवन्द्यं जलनिधिकलनम् सौम्यसाम्राज्यलाभं यं यं यिं सिन्धियोगं नतजनसदयम् आर्यपूज्यार्चिताङ्गं यं यं यिं सिंहनाथम् अमृतकरतलम् आदि अन्त्यप्रकाशम् यं यं इं चित्स्वरूपं सकलदिशयशं रामदूतं नमामि सं साक्षीभूतं विकसितवदनं पृङ्गलाक्षं सुरक्षं सं, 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 सं सत्यगीतम् सकलमुनिनुतं शास्त्रसम्पत्करीयं शं सं सामभेदं निपुणसुललितं नित्यतत्त्वस्वरूपं शं सं सावधानं सकलदिशयशं रामदूतं नमामि ं हं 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 स्वरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतरं हं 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 अन्तरात्मं रविशिशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासम् सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसं सं सकलदिशयशं रावदूतं नमामि